अथ आदित्यस्तोत्रम्। श्रीगणेशाय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः। भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः। शङ्कासो भासवान् दितिनन्दनः। ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विश्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। कोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स न संशयः। रविवारे पठेद् यस्तु नामानि एतानि भास्वतः। पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति च आयुर्दीर्घं च नीरजम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां।
पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीर ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः
कुसार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीर ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः कुसार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः
विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीर ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः
भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः
भूताश्रयो गृहपतिः सर्वलोक नमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभ सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीर ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोक नमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभ सिंहः सर्वात्मा
लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोक नमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान्
भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीर ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोक नमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो
मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीर ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोक नमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च
सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखं वाप्नोति च आयुर्दीर्घं च नीरजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्चः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः शङ्कासो भासवान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्म आत्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः
सौरिर्बिन्धुनतुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद् यस्तु नामानि एतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति च आयुर्दीर्घं च नीरजम्